बोल महालक्ष्मी माता की जय। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद श्रीं ह्रीं श्रीं श्री महालक्ष्मी नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद वायुर्वापमायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वेदपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमावा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति ओ एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योत्सनावं प्रतिष्ठितां वेद आयेव तिष्ठति राजाधिराजाय प्रसय नमो वयं वै श्रवणाय विमहे समेकामान् कामनामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ सहस्रशीर्षा देवं विश्वाक्षं विश्वशम्भवं विश्वनारायणं देवमक्षरं परमं पदम् विश्वदः परमान् नित्यं विश्वन्नारायणकं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरं शाश्वतं नारायणं महाध्येयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मत्तन्नारायणः परः नारायणपरो ध्यानन्नारायणः परः यज्जगञ्जज्जगत्सर्वं दृश्यते
श्रूयते अन्तर्बहिश्चतत्सर्वं अनन्तमव्ययम् विश्वशम्भरम् पद्मघोषप्रदेशाप्यलोकम् अतो निष्ठाभ्यामुपरि तिष्ठति द्वारपालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततकम्भिलाभिन्दुलम्बत्यारोषसन्निभम् तस्यान्ते शिरकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महारग्निर्विश्वाशिर्विश्वलोकः सोऽग्रभुग्भिमयम् तिष्ठन्नाहारवचरक्कविः तिर्यगोर्ध्वपदशाये रक्ष्मयस्तस्य सन्तता सम्प्रापयति सन्देहमापादतलमस्तकः तस्य मध्ये वह्निषिका अनीयोर्वागस्थितः नीलतो यदमध्यस्ता विद्युल्लेखे महास्वरा नीवारशोकमत्तन्मी भीतावः सत्यरूपा तस्याशिकाया मध्ये परमात्मा व्यवस्थितः सप्तम् हतशिवस्य हरिसेन्द्रसोऽक्षरः परमस्वराड् ृतकम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विश्वः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् धनुर्धराय विद्महे सर्वदुःखै च धीमहि तन्नो धरा प्रचोदयात् महादेव्यै च विद्महे भूशक्त्यै च धीमहि तन्नो लीला प्रचोदयात् हंसहंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्त्य प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् पात्यायनाय विद्महे कन्यकुमारि धीमहि दुर्गे प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुख प्रचोदयात् तत्पुरुषाय विद्महे रक्तदुण्डाय धीमहि तन्नानन्दि प्रचोदयात् दाशरथाय विद्महे लीलावल्लभाय धीमहि तन्नो राम प्रचोदयात् महादेव्यै च विद्महे धीमहि तन्नः सीता प्रचोदयात् दाशरथाय विद्महे ऊर्मिलावल्लभाय धीमहि तन्नो लक्ष्मण प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् गोविन्दाय विद्महे गोपीजनवल्लभाय धीमहि तन्नो कृष्णप्रचोदयात् तत्पुरुषाय विद्महे वैमतेयाय धीमहि तन्नो गरुडप्रचोदयात् देवदेवस्य नित्यानन्दभोगो ॐ श्रीं ह्रीं श्रीं कमले कमलाये मन को थोड़ा लेवाई पीछे से थोड़ा सूर्य थोड़ा रूम के ना थोड़ा थोड़ा रूम कर जाना कमलालये प्रसीद प्रसीद
Om Shri
श्री महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं श्री महालक्ष्मी नमः ॐ श्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं श्री महालक्ष्मी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्री ह्री श्री श्री महालक्ष्मी नमः ॐ श्री ह्री श्री कमले कमलालये प्रसीद प्रसीद श्री ह्री श्री श्री महालक्ष्मी नमः ॐ श्री ह्री श्री कमले कमलालये प्रसीद प्रसीद श्री ह्री श्री श्री महालक्ष्मी नमः ॐ श्री ह्री श्री कमले कमलालये प्रसीद प्रसीद श्री ह्री श्री श्री महालक्ष्मी नमः